सदरत्नवन्मकर कुण्डलहार भूषाम् दिव्यायुधोर्जित सुनील सहस्रहस्ताम् रक्तोत्पलाभचरणां भवतीं परेशाम्। चतुर्वेद संस्कृत प्रचार संस्थानम काशी के द्वारा आयोजित हो रहे इस 9 दिवसीय नारी शक्ति विमर्श के इस शुभ वेला में आप सभी का हार्दिक अभिनंदन एवं स्वागत है। आप सभी को विदित है कि चतुर्वेद संस्कृत प्रचार संस्थान का 25वां वर्ष यह रजत जयंती समारोह के रूप में हर्षोल्लास के साथ आवर्ष मनाया जाना है। इसी क्रम में यह प्रथम आयोजन प्रारंभ हुआ है। विगत 6 दिनों से लगातार हम लोग देश विदेश देश के मूर्धन्य मनीषियों के विचारों से अवगत हो रहे हैं। संस्कृत वाङ्मय में नारी शक्ति का क्या स्वरूप है और किस प्रतिष्ठा को नारी ने प्राप्त किया है, उस विषय पर विभिन्न विद्वानों ने विभिन्न रूपों में अपने विचारों को हम सबके सम्मुख प्रकट किया है। आज हमारे बीच में नारी शक्ति विमर्श के अंतर्गत व्याख्यान देने के लिए पलवल से डॉक्टर राजकुमार मिश्र जी उपस्थित हैं। मैं उनका हार्दिक अभिनंदन एवं स्वागत करता हूं। आज के आदरणीय मुख्य वक्ता सुकवि डॉक्टर राजकुमार मिश्र जी के व्याख्यान से पूर्व या उनके परिचय से पूर्व भारतीय परंपरा के अनुसार सर्वप्रथम मंगलाचरण के लिए मैं अपने मित्र डॉक्टर प्रांगेश कुमार मिश्र जी को आमंत्रित करता हूं कि आप मंगलाचरण के द्वारा आज के इस कार्यक्रम का शुभारंभ करें। डॉक्टर प्रांगेश कुमार मिश्र जी। जी ओम नमश्चंडिकायै। खड्गं चक्रगदे शुचापरिघां शूलं भुषुण्डीं शिरः शङ्खं सन्दधतीं करैस्त्रिनयना सर्वाङ्गभूषावृता नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामास्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् अक्षस्रक्परशुं गदे पुलिशं पद्मं दण्डं शक्तिमसिं च चर्मजलजं घण्टां शुराभाजनं स्वने च दधति हस्तैः प्रसन्ना सैभमदिनीमिह महा लक्ष्मीं सरोजस्थिता घण्टाशूलहलाशङ्खमुसले चक्रं धनुः सायकं हस्ताब्जै दधतीं घनान्तविलस शीतां शुतुल्यप्रभा गौरी देहसमुद्भवा त्रिजगता माधारभूता पूर्वामात्र सरस्वती मनुभजे शुम्भादिदैत्यार्दिनी शुम्भादिदैत्यार्दिनी।
बहुत धन्यवाद डॉक्टर प्रांगेश कुमार मिश्र जी को। बहुत ही सुमधुर ध्वनि में आपने माता जगदम्बा की स्तुति की। तदनंतर आज के मुख्य वक्ता डॉक्टर राजकुमार मिश्र जी, जो हम सभी के अनन्य मित्र भी हैं और हरियाणा के संस्कृत महाविद्यालय पलवल में आप सहायक आचार्य के रूप में कार्यरत हैं। वर्तमान समय के प्रतिष्ठित कवियों में, युवा कवियों में आपकी गणना बड़े आदर के साथ की जाती है। कारण यह है कि आपकी जो रचनाएं हैं, आपका जो सृजन है, वह सृजन आज के जो कवि मनीषी हैं, उन कवि मनीषियों के द्वारा भी आपकी कविता का गुणगान किया जाता है। और आप अनेक बना देना के पुरस्कारों से, कविता काव्य के पुरस्कारों से आप सम्मानित हुए हैं, चाहे वो साहित्य अकादमी का बाल कवि पुरस्कार हो, अथवा उज्जैन से कालिदास सम्मान हो, और उत्तर प्रदेश संस्कृत संस्थान से भी कई पुरस्कार आपको प्राप्त हुए हैं। थोड़ा सी हमें आज संचालन में राजकुमार जी के विषय में बहुत चीजें ज्ञात इसलिए नहीं है कि राजकुमार जी एक तो हम लोगों के मित्र हैं, और मित्र की बहुत और दूसरी बात यह है कि आज मुझे आपातकाल में संचालन का दायित्व मिला है, क्योंकि चंद्रकांत जी कहीं व्यस्त हैं और मार्ग में हैं और यथाशीघ्र वो पहुंच रहे हैं। लेकिन ढेर कहाँ से राजकुमार जी को पुरस्कार प्राप्त हुए हैं, या कितने संगोष्ठियों में इन्होंने शोध पत्र का वाचन किया है, या कितने शोध पत्र आपके प्रकाशित हैं, उसकी संख्या हमें नहीं पता है। लेकिन आपके वक्तृत्व से, आपकी प्रतिभा से और आपके कवित्व से हम सुपरिचित हैं और हृदय से आपका सम्मान करते हैं, आपका आदर करते हैं। और आपकी जो निष्ठा है संस्कृत में, काव्य रचना में निष्ठा है, वह वास्तव में अत्यंत प्रशंसनीय है। इन्हीं शब्दों में मैं बस आपका स्वागत करूंगा कि आप एक युवा कवि हैं, और जिस तरह से आप सरस्वती की साधना कर रहे हैं, निश्चित ही एक बड़ा मुकाम आप प्राप्त करेंगे। आज के इस अवसर पर मैं आपका हृदय से बहुत बहुत स्वागत करता हूं और आपके प्रति आभार भी ज्ञापित करता हूं। हमारे बीच हमारे हम सबके अत्यंत आदरणीय और प्रतिष्ठित सुख कवि डॉक्टर अरविंद कुमार तिवारी जी भी उपस्थित हैं। आपका जो उत्साहवर्धन होता है हम सभी के लिए, काव्य सृजन के लिए, काव्य प्रणय के लिए, वह अत्यंत ही प्रशंसनीय है। मैं आपको भी सादर प्रणाम करता हूँ। साथ में हमारे मित्र खगेंद्र कुमार मिश्र जी, इधर पुष्पराज शर्मा जी भी दिख रहे हैं, और आदरणीय प्रोफेसर मंजुलता शर्मा जी। मैं आप सभी के प्रति नतमस्तक हूँ, आप सभी को प्रणाम करता हूँ, और पुनः एक बार राजकुमार मिश्र जी का हार्दिक अभिनंदन एवं स्वागत करते हुए मैं आपको आमंत्रित करता हूँ कि आप अपने विषय अभिराज काव्य में नारी विमर्श, इस विषय पर आपका आज व्याख्यान होना है। और अभिराज राजेंद्र मिश्र जी वर्तमान समय के कालिदास और पद्म पुरस्कार से सम्मानित इस समय के सर्वश्रेष्ठ कवियों में उनकी गणना की जाती है, और नारी के विविध पक्षों पर उन्होंने जो चिंतन उपस्थापित किया है, आप उन्हीं को लेकर के हमारे बीच उपस्थित हुए हैं। विगत दिनों हम लोगों ने मंजुलता शर्मा मैडम का भी व्याख्यान सुना था, जिसमें बहुत सारा उन्होंने उद्धरण अभिराज गुरु जी के काव्यों से हम लोगों के समक्ष उपस्थापित किया था। निश्चित ही आप और भी विस्तृत रूप में इन बातों को हम सबके सम्मुख उपस्थित करेंगे, इसलिए कि आप के ऊपर अभिराज गुरु जी का वरद हस्त भी है, और आप उनके प्रिय शिष्य हैं। निरंतर उनके सानिध्य में आप रहते हैं, आपकी रचनाएं निरंतर उनके द्वारा प्रशंसित होती हैं। तो उन्होंने जिन भावों के साथ नारी विमर्श किया है, वह वास्तविक रूप में हम लोगों के सम्मुख उपस्थित होगा। इसी आशा के साथ मैं एक बार पुनः आपका सम्मान करते हुए आपको आमंत्रित करता हूं कि आप अपने
सुंदर वचनों से हम सबको अभिसिंचित करें। आदरणीय डॉक्टर राजकुमार मिश्र जी। धन्यवादाः। ध्वनि श्रूयते न? आमां श्रूयते। स्मृतापि तरुणातपं करुणया हरन्ति नृणां भङ्गुरतनुत्विषां वलयिता शतैर्विद्युतां कलिन्दगिरिनन्दिनी तटसुरद्रुमालम्बिनी मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी। अस्यां संगोष्ठ्यां ये विराजमानाः विद्वांसः वर्तन्ते। तेषु चातुर्वेद संस्कृत प्रचार संस्थानस्य काशीस्थस्य ये राष्ट्रीय अध्यक्षाः वर्तन्ते। अस्मत् गुरुकल्पाः आचार्याः हरिप्रसाद अधिकारी वर्याः एवमेव अस्माकं मित्रमणयः ये च चातुर्वेद संस्कृत प्रचार संस्थानस्य संयोजकाः वर्तन्ते, संचालकाः वर्तन्ते। चंद्रकांत दत्त शुक्ल महाभागाः ते वस्तुतः संस्कृत जीवनाः वर्तन्ते। तेषां सर्वमपि कार्यं संस्कृतनिष्ठमेव भवति। तेषां पारिवारिकी स्थितिः संस्कृतमयी एव वर्तते। अहर्निशं ते संस्कृतं सेवमानाः दृश्यन्ते। विविधान् सारस्वतान् भव्यान् कार्यक्रमान् आयोजयन्ति। अत्यन्तं प्रथिताः वर्तन्ते चन्द्रकान्त दत्त शुक्ल महाभागाः। एवमेव अद्यतनीयस्य दिवसस्य गोष्ठ्याः संचालकाः वर्तन्ते अस्मन्मित्रमणयः अवनीन्द्र कुमार पाण्डेय महाभागाः। अत्यन्तं भावुकाः वर्तन्ते। एवमेव मङ्गलाचरणं विहितवन्तः यस्माकम् अनुजाः वर्तन्ते, सुकण्ठाः वर्तन्ते, प्राङ्गेश कुमार मिश्र महाभागाः। एवमेव अस्य युगस्य महीयांसः ये कवयः वर्तन्ते। अस्मत् अत्यन्तं प्रियाः श्रेष्ठाः कवयः, समीक्षकाः, समालोचकाः, युवकवयः अस्माकं मित्रमणयः अरविंद कुमार तिवारी महाभागाः। सौभाग्यात् मम सौभाग्यात् अत्र मां श्रोतुं समुपस्थिताः। एवमेव उत्तर प्रदेश संस्कृत संस्थानस्य अत्यन्तं कर्मठाः, संस्कृत प्रचार निरताः, संस्कृत जीवनाः, संस्कृत संवर्धने रताः डॉक्टर जगदानंद झा वर्याः। एवमेव अत्र ये महान्तः जनाः वर्तन्ते श्रोतृरूपेण समुपस्थिताः, तान् सर्वान् यथायथं प्रणमामि। वस्तुतः अद्य चातुर्वेद संस्कृत संस्थानस्य रजत जयन्ती अपि वर्तते अस्मिन् सप्ताहे। तर्हि अयं सप्ताहः चातुर्वेद संस्कृत संस्थानेन तावत् समर्पितः वर्तते नारी शक्ति विमर्शस्य कृते। वस्तुतः नवरात्र पर्व अपि प्रचलति, अतः नारी महिमा जायतां सर्वत्र। अस्माकं संस्कृत वाङ्मये, प्राक्तने वाङ्मये, इदानीं स्थिते वाङ्मये कुत्र नारी विमर्शः कीदृशं परिवर्तते इति सर्वस्य विषयस्य कृते इयं व्याख्यानमाला तावत् अवश्यमेव उपकारिणी भविष्यति। सर्वप्रथम रजत जयंती अवसरे चातुर्वेद संस्कृत संस्थानस्य कृते तत्संचालकस्य चंद्रकांत शुक्लस्य कृते अहं धन्यवादान् वितरामि। यतोहि 25 वर्षाणि व्यतीतानि एतस्याः संस्थायाः। वस्तुतः गौरवास्पदं वर्तते, कोऽपि जनः कामपि यदि संस्थां तावत् प्रारभते, तां संस्थां 25 वर्षाणि यावत् अबाधं नयति इति सामान्या स्थितिः नास्ति। वस्तुतः अत्यन्तं
हास्पदम एतत् कार्यं वर्तते। अतः हृदयेन अहं तावत् अभिनन्दामि चातुर्वेद संस्कृत प्रचार संस्थानं पुनश्च चंद्रकांत शुक्लवर्यं। नामग्रहणे मया विस्मृति अपि विहिता वर्तते। अस्माकं भाग्यधेयात् अस्य युगस्य सर्वश्रेष्ठ प्रख्याताः कवयः अस्माकं मध्ये उपस्थिताः वर्तन्ते। आचार्याः मंजुलता शर्मा महाभागाः, तासामपि अहम् अभिनन्दनं करोमि, प्रणामं च ताः अहं करोमि। मम वक्तव्यस्य विषयः वर्तते अभिराज काव्येषु नारी विमर्शः, नारी शक्ति विमर्शः इति मम विषयः वर्तते। वस्तुतः अभिराजस्य कवितायाम् अनेके गुणाः वर्तन्ते, अनेके गुणाः कवितायाम् अहमहमिकया परापतन्ति। कः गुणः श्रेष्ठः वर्तते, को वा गुणः न्यूनतरः वर्तते इति कथयितुं न वयं शक्ताः स्मः, यतोहि अनेके गुणाः तेषां काव्ये विलसन्तितराम्। अभिराजः इदानीन्तनस्य युगस्य कृते प्रत्येकं कविः भिन्न भिन्न गुणे तावत् समर्थः वर्तते इति स्वमुखात् एव स वदति, प्रागल्भ्यं काश्यपस्याः प्रणति परिमितो बच्चुलालोप्यमानः। अभिराजः इदानीं संस्कृतां वाचं वाग्बधूटित्वेन रूपयति। वाग्बधूटिका इति रूपेण संस्कृतां वाचं सः उत्प्रेक्षते। तर्हि यदि अस्माकं संस्कृतं काचित् वर्तते, बधूटी वर्तते, नवा बधूटी वर्तते, नवांगना वर्तते, तर्हि अंगनायां के गुणाः भवन्ति, कानि कानि अंगानि भवन्ति, तदर्थं संस्कृत वाग्बधूटीं स इत्थं निरूपयति। किं विधं निरूपयति अहं प्रकटयामि। प्रागल्भं काश्यपस्याः प्रणति परिमितो बच्चुलालोप्यमानः। अस्याः वाग्बधूट्याः काश्यपः यः वर्तते, सनातन कवि रेवाप्रसाद द्विवेदी यः वर्तते, सः प्रागल्भ्यं वर्तते, वैदुष्यं वर्तते। प्रागल्भ्यं काश्यपस्याः प्रणति परिमितो बच्चुलालोप्यमानः, बच्चुलाल अवस्थीमानः वर्तते संस्कृत वाग्बधूट्याः। एवमेव कारुण्यं श्रीनिवास रथमहाभागः कारुण्य रस प्रतनने अत्यन्तम् एव अग्रेसरः वर्तते। अतः अभिराजः इत्थं वक्ति, कारुण्यं श्रीनिवासः निभृत रस कथा दीक्षित व्यूढ़ पुष्पा, रोषः कांतो रमायाः, रमाकांत शुक्लस्य रोषः राष्ट्रं प्रति रमाकांत शुक्लवर्यस्य इदानीं दौर्भाग्यात् दिवंगतस्य कीदृशः स्वरः वर्तते, कीदृशः मुखरितः उच्चण्डः च स्वरः वर्तते, तादृशः स्वरः इदानीं कस्यचिदपि कवेः नास्ति। तो रोषः कांतो रमायाः निभृतरस कथा दीक्षित रोषः कांतो रमायाः स्मित चटुल कथा भास्करो वल्लभोऽङ्कः, लावण्यं चाभिराजो जयति नव नवा संस्कृता वाग्बधूटी। अभिराजः सम्यक रूपेण स्वकवितायां लावण्यम् अभिगुम्फति। अभिराज राजेंद्र मिश्र लावण्यं भवति, भवन्तः जानन्त्येव यत् ललना लावण्य प्रख्यत्वं भवति, ध्वनिकाव्य रूपं लावण्यं भवति। अस्माकं ध्वन्यालोके आनन्दवर्धनाचार्येण इत्थमेव निरूपितम्। अर्थात् अभिराज राजेंद्र मिश्रः ध्वनि प्रधानः कवि वर्तते, ध्वनिवादी कवि वर्तते इति अभिराजस्य स्वरेणैव साक्षात् अभिव्यनक्ति। एवमेव अन्यस्मिन् सन्दर्भेऽपि अभिराजो वदति, भिन्न भिन्न कवेः कविता गुणम् वैदग्धिं तनुते सनातन कविर्लोकव्यथां श्रीरथः। वैदग्धिं प्रागल्भ्यं पूर्वस्मिन् पद्ये आसीत्, इदानीं स एव अर्थः अन्य प्रकारेण तावत् गृहीतः अत्र वर्तते। वैदग्धिं तनुते सनातन कविर्लोकव्यथां श्रीरथः, प्राचार्य सच बच्चुलाल उभयीं वृत्तिं समं गाहते। सौशब्द्यं कविभास्करः सबलतां पुष्णात्ययं वल्लभो, माधुर्यं सुकुमारतां पुनरहो युङ्क्ते भिराजी सुतः।
अभिराजस्य कवितायाः गुणः यः वर्तते स वदति स्वकीयस्य गुणस्य विषये माधुर्यं सुकुमारतां पुनरहो युङ्क्ते भिराजी सुतः। सुकुमार मार्गस्य अयं कवि वर्तते, अतः जस्य मनः मधुरं भवति तस्य काव्ये नारीणां सुन्दरं वर्णनं तु भवितुम् अर्हति एव इति पदेनापि तावत् भवन्तः अवगन्तुम् अर्हन्ति। नारीणाम् इदानीं यत् काव्यं भवति, यतोहि इदानीम् अहम् आधुनिक काव्य संदर्भे एव, विशेषतः विराज काव्य संदर्भे एव किञ्चित् वक्तुम् अत्र समुपस्थितः। अभिराजस्य काव्ये नारी स्पर्शस्य विविधाः स्वराः, विविधानि रूपाणि द्रष्टुं शक्यन्ते। क्वचित् अभिराजस्य काव्ये नारी समस्यासु बहुविधासु कन्यापीडनं, भ्रूणहत्या, यौतुकं, दहेज इति रूपेण परित्यागः, सामाजिक भेदभावः, असमानता, तस्मिन् विषये अभिराजः अग्रेसरः दत्तावधानः कवि वर्तते। अभिराजः नारी चेतनायाः वस्तुतः कवि वर्तते एव इत्यत्र नास्ति सन्देहः। यतोहि अभिराजेन यत् महाकाव्यं प्रणीतं जानकी जीवनं, तस्य जानकी जीवनस्य नायिका या वर्तते सा सीता वर्तते। इतः पूर्वं इतः नाम्ना इव प्रकटितं भवति यत् जानकी जीवनस्य नायकः कः भवितुम् अर्हति। इतः पूर्वम् अस्माकं संस्कृत वाङ्मये महाकाव्यस्य नायकः पुरुषः एव भवति स्म, पुरुष प्रधानः नायकः भवति स्म महाकाव्य लक्षणेपि। पुनश्च काव्यानि यदा अस्माभिः दृश्यन्ते तर्हि सर्वेषु काव्येषु नारी एव तावत् पुरुषः एव नायकरूपेण चित्रितो भवति स्म। किन्तु अभिराजः नवीनं प्रस्थानं रचयति नारी संदर्भे स अत्यन्तं तावत् जागरूकः संवेदनाशीलः कवि वर्तते। अतः तेन रामनाम्ना अर्थात् रामं नायकीकृत्य काव्यं न प्रणीतं, प्रत्युत सीतां नारी वेदनायाः स्वरम् उद्घाटयितुं, नारी स्पर्शस्य तावत् रमम् उद्घाटयितुं नारीमेव सः नायकी करोति स्वकाव्यस्य। तर्हि अत्र अस्मिन् जानकी जीवन महाकाव्ये बहुविधाः स्वराः अस्माभिः द्रष्टुं शक्यन्ते। यदा सीतायाः विवाहानन्तरं तावत् प्रस्थानं भवति, अयोध्यां प्रति यदा प्रस्थानं भवति, तदा सा सीता मातरम् आलिङ्ग्य रोदिति। सा वदति, किं वदति? चिनोति का सम्प्रति देव पुष्पं, मातरं प्रति सा वदति। रोदनं कुर्वती सा मातरं वदति, चिनोति का सम्प्रति देव पुष्पं, हे मातः, इतः पूर्वं तु अहमेव पुष्पाणि चित्वा पूजार्थं पुष्पाणि चित्वा ददामि स्म। यदा अहं गच्छामि तदा कः दास्यति? तव कृते पुष्पं चित्वा पूजार्थं कः दास्यति? चिनोति का सम्प्रति देव पुष्पं, रुणद्धि का वा भवतीं प्रयत्नैः, रुणद्धि का वा भवतीं प्रयत्नैः, विलिम्पति द्वार भुवन चकावा, बदाम बकाते कुरुते सपर्याम। चिनोति का सम्प्रति देव पुष्पं, पुष्पं कः दास्यति? इतः परं रुणद्धि का वा भवतीं प्रयत्नैः, भवत्याः द्वारं कः रुणद्धि यदि अहं गच्छामि, विलिम्पति द्वार भुवन चकावा, द्वार भुवः लेपनं कः करिष्यति यदा अहं गमिष्यामि। बदाम्ब काते कुर्ते सपर्याम, हे अम्ब ते सपर्याम ते सेवां कः करिष्यति इतः परम् इति सीता तावत् चिन्तातुरा वर्तते स्वप्रस्थान काले। एवमेव सीता गन्तुं न वाञ्छति, तथापि सा गच्छति एव, मर्यादा वर्तते। तर्हि सीता अत्यन्तं संवेदनाशीला भूत्वा मातरं तावत् उपालभते। यतोहि सीतायाः जन्म सर्वे जानन्ति यत् पृथिवीतः जायते। सीता तावत्
एवं प्रकारेण साक्षात् पुत्री नास्ति, धरणीतः सा जायते, धरणीतः सा उत्पन्ना वर्तते, अतः सा वदति, किं वदति, अत्यंतं कारुणं प्रसंगं भवन्तः पश्यन्तु, न चास्मि जाता तव पूति कुक्षौ मातरम् उपालभते, प्रस्थान काले मातरम् उपालभते, किं वदति सा, न चास्मि जाता तव पूत कुक्षौ यतोऽसि मातर मयि दारुणात्वम्, न चास्मि जाता तव पूत कुक्षौ यतोऽसि मातर मयि दारुणात्वम्, भुवि प्रलीनाम अनुभूयनूनम जहासि माम निष्प्रिय लोष्ठ बुद्ध्या, अहम तु भूमितः उत्पन्ना अस्मि, अतः लोष्ठ बुद्ध्या त्वं माम जहासि, त्वं माम तेजसि इति रूपेण स्वकीयम् उद्गारं व्यनक्ति सीता। पुनश्च सीता यदा प्रस्थानं विदधाति तदा तस्याः जनकस्य कीदृशी स्थितिः वर्तते, जनकः स्वयम् एव विदेहराजः वर्तते, तथापि सः अभिज्ञान शाकुन्तलस्य कणव इव अत्यन्तं दुःखातुरो भवति। जनकः वदति, जनकः सीता प्रस्थानं विलोक्य स्वकीयं भावं मनसि तावद् वदति, उपस्थापयति वा, किं वदति, सुखी प्रोड्डीना स्यात् कथमपि सलाका भवनतः, सुखी प्रोड्डीना स्यात् कथमपि सलाका भवनतः, तथापि व्याहारा अमृत रस सिक्ताः न विरताः। सीता तु गता, किन्तु तस्याः व्याहाराः, तस्याः व्याहृतयः, तस्याः व्यवहाराः न गताः, मम मानसे एव गुञ्जन्ति। गतायां सीतायां स्वजनमहितायाम् अपि तथा न तस्याः सद्भावाः स्मृतिपथमपास्य व्यपगताः। सीतायाः ये सद्भावाः वर्तन्ते, ये सद्विचाराः यद्वा आचरणं वर्तते, तत्सर्वं मम मानसे एव तिष्ठति, कुत्रापि अन्यत्र न गच्छति। एवं सीतायाः जीवनशैली वर्तते, तां जीवनशैलीम् अवलम्ब्य साक्षात् विदेहराजोऽपि दुःखितो भवति। एवमेव अस्माकं जीवने या नारी वर्तते, तस्याः नार्याः बहुविधं भवति, बहुविधं दायित्वं भवति। इदानीन्तने काले तु आजीविका साधनेपि नारीणां साहाय्यं सर्वत्र जायते, अतः एकम् अन्यदपि तावत् दायित्व योगनम् अत्र वर्तते स्त्रीणां कृते विशेषतः। इदानीं बहुविधेषु रूपेषु अपि, बहुविधेषु दायित्वेषु अपि नारी अत्यन्तं समर्था भवति, पुरुषापेक्षया अत्यन्तं सर्वस्मिन् कार्ये समर्था भवति। अभिराजः एनामेव अवस्थां निरूपयति। किं वदति कविः जानकी जीवनस्य, हसन् सः नारीम् अर्थात् सीतां धरारूपेण उत्प्रेक्षते, यथा धरायां पृथिव्यां वा यथा सर्वसहिष्णुत्वं भवति, तथैव नारीषु भवति। विविधानि परिवर्तनानि नारीणां जीवने आयान्ति, नार्यः च अनुभवन्ति तानि परिवर्तनानि, तथापि विकृतिं नार्यः न लभन्ते, विकृतिं न व्रजन्ति। पुरुषाणां वस्तुतः नारी तु संबलभूता एव वर्तते, अतः विविधदायित्वे सर्वसहिष्णुत्वे च तासां शक्ति भवति। अभिराजः मुखरयति, किं मुखरयति अभिराजः, हसन्ति सस्योघैस्तुहिन पतनैः कंपिततनुः, हसन्ति सस्योघैस्तुहिन पतनैः कंपिततनुः, ज्वलन्ति नैदाधै प्रखर किरणैर्ग्रीष्म समये, यथा तोषं याता विविध परिवर्तैरपि धरा। यथा धरा किं भवति, धरा सदैव हसन्ती भवति, सस्योघैः तुहिन पतनैः सस्योघैः सदैव हसन्ती भवति नारी धरा। पुनश्च कंपित तनुः भवति, केन प्रकारेण कंपित तनुः धरा भवति, तुहिन पतनैः, बर्फबारितः तुहिन पतनैः
तुहिन पत्नैः कंपित तनुः धरा भवति ज्वलन्ती नैदाघैः प्रखरकिरणैः सूर्यस्य प्रखरैः आतपैः इयं धरा ज्वलन्ती अपि भवति तथापि इयं धरा सदैव यथा तुष्टा भवति तथैव नारी अपि विविधान् परिवर्तान् सोढ्वापि सदैव सुखिता एव भवति कदापि विकृतिं सा न लभते तो यथा तोषम याता विविध परिवर्तैर्यं कन्यापि भ्रमति नितरां नैति विकृतिम् एवं विधः अभिराजस्य स्वरः वर्तते नारीम् अवलम्ब्य नारी वस्तुतः अत्यन्तं शक्ति संपन्ना वर्तते अबला नास्ति सर्वगुण समर्था वर्तते शक्तिमत्ता नारीषु वर्तते इति अभिराजः चिन्तयति निरूपयति च एवमेव कन्यायाः विविध दायित्व निर्वहणे भवन्तः अभिराजस्य विचारं पश्यन्तु नारीं दृष्ट्वैव कभी किमपि वर्णयति कल्पनाशक्त्या न वर्णयति कल्पनाशक्त्या तु तावत् रोचकतां जनयति किन्तु वास्तविके जीवने यादृशं परिदृश्यं घटमानं भवति तादृशीं परिस्थितिम् आकलय्य एव कविः काव्यं निरूपयति नारीणां योगदानम् अभिराजः सम्यक् रूपेण तावत् वीक्षते नारी सर्व दायित्व निर्वहणे कियती शक्तिमती वर्तते तां नारीं एवं प्रकारेण अभिराजः विलोक्य वर्णयति किं वर्णयति सुतेयं पत्नीयं भवन बधुकेयं च भगनी नारीणां विविधं रूपं पश्यन्तु रूप संबंध पालने बहुविधा संबंधा नार्या तावत् निर्वाहतव्याः भवन्ति तथापि नारी कदापि श्रान्ता न भवति सर्वेषु संबंधेषु मधुरत्वम् एव नारी जनयति मधुर रसं जनयति पुरुषस्तु कदाचित् क्लान्तो भवति श्रान्तो भवति किन्तु नारी हसन्ती सर्वमपि संबन्धजातं तावत् स्थापयति रक्षति च सुतेयं पत्नीयं भवन बधुकेयं च भगिनी ननान्देयं स्वश्रुस् तनयदयितेयं च जननी सुतापि भवति इयं नारी सुतापि भवति पत्नी अपि भवति भवन बधुका भवन बधू अपि भवति गृहस्य बधू अपि भवति भगिनी अपि भवति ननान्दापि भवति पुनश्च ननद इति उच्यते श्वश्रुरपि भवति तनयदयिता पुत्रवधू अपि भवति जननी अपि नारी भवति सखी भवति सखी नप्त्री पौत्री किमधिकमहो गौरवपदं सखी अपि भवति नारी नप्त्री अपि भवति नातिन इति उच्यते नप्त्री अपि भवति पौत्री अपि भवति किमधिकमहो गौरवपदं अभिराज नारी किं किं भवति अभिराजोऽपि श्रान्तः भवति वर्णयितुम् अतः तावत् संवृत्ति वक्रता रूपेण यदा अभिराजः नारीणां महत्व प्रतनने यदा विफलो भवति श्रान्तो वा भवति तदा सापि संवृत्ति वक्रतायाः आश्रयं विदधाति आश्रयं स्वीकृतति किं पदस्य प्रयोगेन एतान् सम्बन्धान् अभिराजः निरूप्य यद् विरमति सः वदति किं अहं कथयामि किमधिकमहो गौरवपदं न किं धत्ते कन्या द्रुहिण रचनायाः अनुपमा एवं विधा नारी भवति एवं विधा तस्याः शक्ति भवति यत् सर्व संबंध निर्वहणे सा समर्था भवति एवमेव नारीणाम् अनुरागः अत्यन्तं निश्चलः निर्मलश्च भवति सः पतौ अथवा संबंध निर्वहणे कीदृशी सा नारी कीदृशी समरसा भवति इति चित्रं भवन्तः पश्यन्तु यदा सीतायाः अपहरणटिकायां तां स्थापयति यदा रामाज्ञया यदा हनुमान् तत्र प्राप्नोति तदा हनुमन्तं रामं प्रति सन्देशं प्रेषयति सन्देश प्रेषणे सीतायाः अर्थात् नार्याः स्वपतिं प्रति कीदृशः अनुरागः कीदृशः अपारः रसमयः सम्बन्धः प्रेमरसः वा वर्तते इति भवन्तः आकलयितुम् अनुमातुं वा शक्नुवन्ति सीता किं वदति तस्याः उद्गारं भवन्तः आकलयन्तु अवश्यमेव अश्रुपातं जनयति किं वदति सीता
दिनानि यातानि विना भवन्तम। हे हनुमन, यदा त्वं इतः गच्छसि तदा मम स्वामिनं रामं प्रति अयम् अमुं संदेशं कथय। कम संदेशं कथय। दिनानि यातानि दिनानि यातानि विना भवन्तं निशा व्यतीता रघुनाथ यावा। भवन्तं विना यानि दिनानि मे व्यतीतानि या च निशाः व्यतीताः भवन्तं विना प्रभो तब तदायुर्न जिजीव सीता ध्रुवं विना विजानीहि च तद्विनष्टम्। तावत् परिमितम् आयुः सीता न जिजीव। सीता न जीवितवती। यानि दिनानि भवन्तं विना गतानि अत्र मम लंकायां स्थितवत्याः। पुनश्च याः निशाः अत्र मम लंक श्रूयते। श्रूयते। आमां श्रूयते जी। आम तर्हि तो लंकायां स्थितवत्याः सीतायाः यानि दिनानि व्यतीतानि याश्च निशाः व्यतीताः तावत् परिमितम् आयु सीता न जीवितवती इति सीता स्वमुखात् एव वदति। अतः संबंधः दुष्टो भवति। दुष्टस्य अस्य संबंधस्य उदाहरणं भवन्तः द्रष्टुं शक्नुवन्ति। एवमेव नारी अबला नास्ति। एवं नास्ति यत् सा सर्वमपि सहेत। अतः अभिराज काव्ये सीतायाः तावत् तीव्रः स्वरोऽपि वर्तते, क्वचित् लक्षितो भवति। यदा परीक्षायाः कृते अग्निपरीक्षायाः कृते यदा रामः विवशो भवन् यदा सीतां वदति तर्हि सीता तावत् प्रतिकारमपि विदधाति। अतः प्रगतिवादस्य कविता वर्तते। एवं नास्ति यत् नारी सर्वमपि यत् किमपि स्यात् तत् सहेत। एवं नास्ति। नारी वदति, उच्चस्वरेण नारी वदति। किं वदति? यदा रामस्य आज्ञां शृणोति यत् एवं कर्तव्यं वर्तते, परीक्षा दातव्या वर्तते, तर्हि सीता वदति, तृणाय मत्वा विभवान् सहत्वया वनं मया स्वीकृतमार्ति संकुलं मनोरतिर्मे परिलक्षिता ददा शरीर शुद्धि पुनरद्य लक्ष्यते। एवं प्रकारेण सीता उच्चस्वरेण वदति। हाँ, पूर्वं तु पूतेन मनसा हृदयेन प्रेम केन प्रकारेण भवति? पूतेन मनसा हृदयेन भवति, शरीरेण न भवति। पूर्वं तु यदा अहं त्वया सह वनम् आगन्तुं कामा आसम् तदा तु शरीर शुद्धि त्वया न परिलक्षिता, प्रेम एव परिलक्षितम्। अत्र शरीर शुद्धि तावत् त्वया परीक्ष्यते। एवं प्रकारेण न्यक्कारं विदधाति सीता। एवं तावत् स्वाभिमानस्य स्वरः सीतायाः चित्रतः वर्तते अभिराज राजेन्द्र मिश्रवर्येण स्वकीय काव्ये। पुनश्च स्पर्शः जातः। रावणेन सीतायाः स्पर्शः कृतः। तस्मिन् स्पर्शे सीतायाः कोऽपराधः? किं तया अपराधं वर्तते सीतया? सीता वदति स्वाभिमानं स्वकीयं सौशील्यं सीता सम्यक् रूपेण जानाति। अतः सा वदति, स्वाभिमानेन वदति। किं वदति? न गात्रमासीत् मदधीनमर्दितं। मम गात्रं तदा मदधीनं नासीत्। न गात्रमासीत् मदधीनमर्दितं ततो न वैवस्यमसोढुमर्हसि कथं न मे त्वं हृदयं वसानुगं तुदाश्रयं पश्यसि वीरपावनम्। एवं प्रकारेण सीता तावत् स्वकीयं विचारम् उच्चस्वरेण स्थापयति। स्वकीयं पक्षं विचारं किं स्वकीयं पक्षं वदति। अहं केन प्रकारेण अपवित्रा नास्मि। मम शरीर शुद्धि इदानीमपि वर्तते, मनः शुद्धि तु वर्तते एव। एवं प्रकारेण अभिराज काव्ये न केवल जानकी जीवने एव प्रत्युत बहुविधासु काव्येषु ये विषयाः वर्तन्ते तेषु विषयेषु नार्याः स्वरः
नार्याः महिम्नः स्वरः सर्वत्र गुञ्जितो वर्तते, सर्वत्र स्पष्टः वर्तते। गलज्जलिकायामपि एवमेव बहुत्र तावत् एतादृशः स्वरः अस्माभिः श्रोतुं शक्यते। अभिराजेन तु प्रभूतमात्रायां गलज्जलिका काव्यं प्रणीतं। मन्ये यावत् संख्याका गलज्जलिका अभिराजेन प्रणीता, तावत् संख्याका गलज्जलिका केनापि अन्येन कविना न प्रणीता। मन्ये षट्शतमिताः गलज्जलिकाः अभिराजेन प्रणीताः वर्तन्ते। षट् संग्रहाः, सप्तवा संग्रहाः तु प्रकाशिताः वर्तन्ते। मन्ये पंच संग्रहाः तु मम पार्श्वे एव वर्तन्ते। अन्योपि तावत् संग्रहौ स्तः इति मन्ये। तावत् स्वगलज्जलिका काव्येपि अभिराजः नार्याः स्वरम् उपस्थापयति। कन्या, यदि कन्या जायते, इदानीं दुर्विचारः वर्तते जनेषु। कन्यायाः जन्म यदा जायते तर्हि पुत्रस्य जन्म यदा न भवति, कन्या उत्पन्ना भवति, तर्हि बहूनां जनानां, बहूनां वा परिवाराणां मनः म्लानं भवति। अभिराजस्तु तावत् सर्वान् जनान् उत्साहयति, प्रेरयति च। कन्यायाः जन्म वस्तुतः असाधारणं भवति। भाग्यवतां जनानां गृहे एव कन्यायाः जन्म जायते। अभिराजः स्वकवितायां मुखरयति। किं वदति? गायमङ्गलं दुहिता जाता, गायमङ्गलं गानं कुरु मङ्गलस्य दुहिता जाता वर्तते। गायमङ्गलं दुहिता जाता वितरमोदकम, आहा, वितरमोदकम दुहिता जाता, लड्डू बांटो कन्या हुई है, वितरमोदकम कन्या जाता। एवं प्रकारेण पुत्र एकलः प्रायो रोदित, पुत्र एकलः प्रायो रोदित संप्रति तस्य वयस्या जाता। पुत्रः तु एकलः एव आसीत्, इदानीं तस्य पुत्रस्य, एकलस्य पुत्रस्य वयस्या अपि जाता वर्तते, सखी अपि जाता वर्तते कन्यारूपेण। सुतां विना क्वनु पूता कुक्षिः। अभिराजस्तु सुतां विना मातुः कुक्षी अपि कुक्षिमपि पूतां न मनुते। सुतां विना क्वनु पूता कुक्षिः स्मितवदनेति चिन्तया माता वर विष्णोः पूजावसरो में। यदा वरः कन्यां गृहीतुम् आगमिष्यति तर्हि तस्य वर विष्णोः अहं पूजां करिष्यामि। एतादृशम् अवसरं कन्या प्रददाति स्वपित्रे। किं वदति? वर विष्णोः पूजावसरो में पितेव मनुते दतौ विधाता, विना जानकीं क्वनु जनकत्वम्। जनकः यद्यपि राजा वर्तते, तथापि जनकस्य जनकत्वं जानकीं विना नास्ति इति अभिराजः मुखरयति। विना जानकीं क्वनु जनकत्वं क्वनु रामायण कथावदाता। एका नारी किं कर्तुं प्रभवति? यदि सीता न अभविष्यत् तर्हि रामायणवत् महाकाव्यमपि प्रणीतं न भविष्यत् इति अभिराजस्य विचारः वर्तते। विना जानकीं क्वनु जनकत्वं क्वनु रामायण कथावदाता। कुलदीपं जनयिष्यति पुत्री सोऽपि भविष्यति भाग्य विधाता। शतसाहस्र सुखमूलं दुहिता स्वसा सुसाम्बा जाता जाता। एवं प्रकारेण अभिराजः नार्याः स्वरम् उद्घोषयति। पुनश्च अभिज्ञान शाकुन्तलस्य मन्ये पंचमे अंके पद्यं वर्तते। अतः परीक्ष कर्तव्यं विशेषात् संगतं रह अज्ञात हृदयस्येवं वैरी भवति सौहृदम्। अमुम अस्य पद्यस्य अमुम आशयं नारी चेतनायाम् अभिराजः इत्थम् उपयुङ्क्ते। किम् उपयुङ्क्ते वदति? अज्ञातहृत् सुबैरी भवति स्मरोत्सवः, अज्ञातहृत् सुबैरी भवति स्मरोत्सवः। हृदयं ततः समर्पय बन्धु शनैः शनैः, सुहृदा मनोनुरञ्जय बन्धु शनैः शनैः। शनैः शनैः कवितायाः तावत् एकः पदबन्धः वर्तते, एकं शेर वर्तते। अत्र
एवं प्रकारेण अभिज्ञानस्य अभिज्ञान शाकुन्तलस्य तावत् भाव अत्र विन्यस्तः वर्तते। पुनश्च कन्यायाः कृते या समस्या वर्तते, यौतुक समस्या वर्तते, अथवा ससुरालये कन्यायाः पीडनं प्रतारणं वा यत् वर्तते, तस्याः स्थितेः अभिराजः तावत् अभिज्ञान शाकुन्तलस्य प्रतीकम् अवलम्ब्य वर्णनं करोति। किं वदति? कण्वपुत्र्या उदन्तं स्मरन्तः शुचाः। कण्वपुत्र्याः अर्थात् शकुन्तलायाः कण्वपुत्र्याः उदन्तं समाचारं वार्तां वा, कण्वपुत्र्याः उदन्तं स्मरन्तः शुचाः, शुचाः हरिणाः मृगाः वा, कण्वपुत्र्याः उदन्तं स्मरन्तः शुचाः सन्दिहन्त्येणकाः स्यन्दने स्यन्दने इति अभिराजस्य भावः वर्तते। नारी महत्व विषये कीदृशः संवेदनाशीलः अभिराजः कवि वर्तते। कण्वपुत्र्याः उदन्तं प्रत्याख्यान अभिज्ञान शाकुन्तले किं घटितम् आसीत्? प्रख्यानात्मकं राज्ञः दुष्यन्तेन प्रख्यानात्मकं कष्टं शकुन्तलायै प्रादायि। अभिराजः किं वदति? अथ तं तस्याः कष्टं विलोक्य इदानीम् आश्रमस्थाः जनाः किम् अनुभवन्ति? यत् दुष्यन्तेन सम्यक् न विहितम्। इदानीन्तने अपि जगति एवं भवितुमर्हति। यदि एकस्य जनस्य यदि कन्या कुत्रचित् विवाहिता भवति, तत्र समस्या यदि भवति, तर्हि पिता चिन्तयति एकया कन्यया तु समस्या सह्यते, परंतु मम अपरा या कन्या वर्तते सा समस्यां न सहेत। अतः पिता पारिवारिक जनश्च अत्यन्तं जागरूको भवति। एतादृशः विचारः अभिराजस्य काव्येन वर्णयति यत् कण्वपुत्र्याः उदन्तं स्वरन्तः शुचा, कण्वपुत्र्याः उदन्तं स्वरन्तः शुचाः सन्दिहन्त्येणकाः स्यन्दने स्यन्दने इति रूपेण अभिराज। पुनश्च अभिराजः एवमपि सम्यक् जानाति यत् राष्ट्रे कियानपि विकासः स्यात्, कियदपि सुशासनं स्यात्, यदि नार्याः अपमानं वर्तते तर्हि किमपि स्थिरं नास्ति, किमपि सुस्थिरं नास्ति, किमपि सम्मानजनकं भवितुं नार्हति। यत्र नारी निराशां भुनक्ति, यत्र नारी तावत् नैरास्यं तावत् दुःखं वा सहते, तादृशे राष्ट्रे कल्याणं न भवितुम् अर्हति। तादृशं राज्यमपि सम्यक् नास्ति। अतः एतादृशं स्वरम् अभिराजः प्रकारान्तरेण उपस्थापयति। किं कथयित्वा उपस्थापयति? भवन्तः अवगच्छन्, भवन्तः तावत् शृण्वन्तु। जानकी सा यथा हन्त निर्वासिता। जानकी सीताम् अवलम्ब्य तावत् नारी महिमानम् अभिराजः वर्णयति। यत् नार्यस्तु पूज्यन्ते रमन्ते तत्र देवताः इत्यस्य पद्यस्य तावत् प्रकारान्तरेण तावत् भावम् अभिराजः गुम्फति। किं वदति? जानकी सा यथा हन्त निर्वासिता, जानकी सा यथा हन्त निर्वासिता, राम राज्यं रजक राज्यमेवोच्यताम्। यथा जेन प्रकारेण जानकी निर्वासिता वर्तते, एकेन पामरेण रजकेन यत् कथितं तन्निशम्य यदि जानकी रामेण निर्वासिता भवति तर्हि तद् राज्यं रामराज्यं नास्ति। वस्तुतः तु कार्यं कः करोति? सीतायाः निर्वासनस्य कार्यं कः करोति? रामः न करोति, रजकः करोति। अतः रामराज्यं तद् नास्ति। वस्तुतः रामराज्यं रजक राज्यमेव वर्तते। अतः रामस्य राज्ये नार्याः तावत् महिमा भवति, नार्याः तावत् प्रकृति भवति, प्रकृतिबाधकं किमपि तत्त्वं न भवति। अतः यदि रामोपि यदि एवं करोति तर्हि कवये अस्मै अभिराजाय तत् न रोचते। अतः रामराज्यमपि रजकराज्यमेव उच्यताम् इति स वदति। यदा कोऽपि जनः, कोऽपि रजकतुल्यः जनः यदि एवं निर्वासयति सीतां तर्हि कवेः अयमेव अभिप्रायः तावत् प्रकटितो भवति। मन्ये मया बहुकालः तावत् स्वीकृतः वर्तते, अवसरः समाप्तः वर्तते। अतः भवद्भ्यः सर्वेभ्यः श्रोतृभ्यः भूयोपि अहं
धन्यवादान हार्दान प्रकटयन स्वकीयां वाचम अत्रैव अवसायामि। जयतु संस्कृतम जयतु भारतम। एक बारम भूयोपि धन्यवादान वितरामि। नमो नमः। बहुत शोभनम, बहुत शोभनम, शुभ आशीर्वाद, बहुत सुंदर, आज आनंद आ गया। जी प्रणाम जी, आशीर्वाद है आपका। बहुत सुंदर, बहुत बढ़िया लिखा और बहुत सुंदर पढ़ा आपने। और मैं तो यही कहूंगी कि वाकई लगा अभिराज को पूरा उतारा है, बहुत आनंद आया। संचालक महोदय एवं अग्रे सारिता अवनीन्द्र जी। नहीं, आप आ गए हैं तो फिर पूछना क्या है। धन्यवाद। आपकी वाणी सबके श्रवण विवरों को पहुंचे। बहु शोभनम चंद्रकांता विभालये। नहीं बहु शोभनम। यद्यपि हम आदौ मार्गे आसम क्वचित् सद्यः प्राप्य एव भवद्भिः सह इदानीं सम्बद्धो जातः। मित्राणि, अद्य यः खलु अस्माकं संस्कृतवाङ्मये नारी शक्ति विमर्शः इति विषयम् आदाय येषां विदुषाम् इदानीं यावत् वयम् अद्य विशिष्टं तावद् व्याख्यानम् अस्माभिः श्रुतं तद् नूनमेव अत्यन्तं स्तुत्यं वर्तते, अत्यन्तं ग्राह्यं वर्तते। अतः एतेभ्यः महोदयेभ्यः अस्मत्पक्षतः भूयांशो धन्यवादाः। वस्तुतः नारी संदर्भे तेषां कवीनां त्रिवेणी कवीनाम् इति संवेदनशीलो तेषां संवेदनशीलता यथा भवद्भिः यत्र प्रतिपादिता तद् जानकी जीवनं यदि एकं ग्रन्थम् आदाय यदि तावत् एतादृशं किमपि वैशिष्ट्यं वयम् अत्र श्रुतवन्तः, उत्तमम्। इदानीं दर्शनमपि जायते, अरविन्द भ्रात्रा दर्शनमपि इदानीं भ्राता कारयति। जानकी जीवन एकम् इतोपि किमपि कथनीयं वर्तते। अहमपि दर्शयामि। अभिराजं गुरुवर्यम् अभिराजम् अवलम्ब्य आलक्ष्य च मयापि एकं काव्यं एकः ग्रन्थः तावत् सज्जीकृतः प्रणीतो वा वर्तते। संस्कृत कवितायाः अभिराज युगम्, संस्कृत कविता का अभिराज युग इति तावत् विपुलाकारो अयं ग्रन्थः वर्तते। संस्कृत कवितायाः अभिराज युगम्। आम्, बहुत सुंदर। अत्रापि अभिराज चरितम् इति इदानीं कम्पिटिशन् जायमानम् अस्ति। अभिराज की गजल पर मेरे कभी पढ़ूंगी जरूर। अभिराज की गजल मुझे बहुत पसंद है। जी, सचमुच बहुत अच्छी है। और आपका जो है भगनी, आपका भी कार्य बहुत उत्कृष्ट हुआ है। जो उत्तर प्रदेश संगीत यहाँ से छपा है आपका ग्रंथ, राष्ट्रीय संगीत संस्थान से परिक्रमा वाला, परिक्रमा काव्य की परिक्रमा, बहुत उत्कृष्ट। इस बार सिलेबस में लग गया, यहाँ पे उत्तर प्रदेश में लग गया, इधर हमारे यहाँ बड़ी अच्छी समीक्षा है। बड़ी अच्छी उत्तर प्रदेश के पाठ्यक्रम में भी उसे नई शिक्षा नीति में सम्मिलित किया गया है। इसके लिए बधाई है विद्या को। आगे मैं समय न लेते हुए पहले मैं धन्यवाद ज्ञापन, क्योंकि जो व्याख्यान की एक प्रक्रिया है वो पूर्ण कराना चाहता हूं। अतः मैं आज के इस व्याख्यान सत्र की व्याख्या धन्यवाद ज्ञापयिता महोदय गोरक्षनाथ संस्कृत महाविद्यालय के आचार्य विद्वान दार्शनिक श्रीमान प्रांगेश कुमार मिश्र जी उपस्थित हैं। मैं चाहूँगा कि हमारे विद्वान वक्ता महोदय तथा वैदुष्य आभा से सुशोभित इस पटल पर समुपस्थित विद्वानों के प्रति आप आभार ज्ञापित कर कार्यक्रम को संपूर्णता की ओर ले चलें। डॉक्टर प्रांगेश मिश्र जी, स्वागत। जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते, स्वाहा स्वधा नमोस्तुते। अद्य अतीव हर्षस्य अयम् अवसरः। उत्तर चातुर्वेद संस्कृत प्रचार संस्थानं काशी इति संस्थापक्षतः
रजत जयंती समारोहे अस्मिन् नवरात्र पर्वणि अद्य इयं संगोष्ठ्या आयोजिता वर्तते। नवरात्र पर्वणः शुभावसरे नारी शक्ति विमर्श विषये अस्यां संगोष्ठ्याम् अद्य सप्तमे दिवसे अस्माकं मध्ये मुख्यवक्तृरूपेण समुपस्थिताः अस्माकम् अग्रजाः विद्वांसः पंडिताः अस्माकम् अतीव सुपरिचिताः अस्माकं प्रियाः अग्रजाः बाल्यकालादेव वयं सुपरिचिताः। पलवल हरियाणातः डॉक्टर राजकुमार मिश्र महोदय तथा च अत्र समुपस्थिता आदरणीया प्रोफेसर मंजुलता शर्मा महोदयाः, अग्रजाः युवा कवयः डॉक्टर अरविंद कुमार तिवारी महोदयाः, संचालकाः अद्यतनीयाः डॉक्टर अरविंद कुमार पांडेय महोदयाः, मित्राणि डॉक्टर खगेंद्र कुमार मिश्र महोदयाः, श्रीमन्तः पुष्पराज शर्मा महोदयाः। अद्य अस्मिन् कार्यक्रमे रजत जयंती समारोहस्य अवसरे यः विषयः अद्य अत्र आयोजकैः डॉक्टर अग्रजैः डॉक्टर चंद्रकांत दत्त शुक्ल महोदयैः निर्धारितः नारी शक्ति विमर्शः अतीव नवीनः चिन्तनीयः विषयः आसीत्। यद् चातुर्वेद संस्कृत प्रचार संस्थानं तु सर्वदा निरन्तरं सततं संस्कृत जगति नूतनाः कार्यक्रमाः अनेन संस्थानेन आयोज्यन्ते, किन्तु नारी शक्ति विमर्श विषये नवरात्र पर्वणः शुभावसरे अयं कार्यक्रमः अतीव विशिष्टः सञ्जातः। अस्मिन् कार्यक्रमे विगत दिवसेषु देशस्य ये विद्वांसः प्रमुखाः विद्वांसः कवयः महत्वपूर्णाः विद्वांसः ये सन्ति तेषां व्याख्यानानि वयं श्रुतवन्तः। अद्य अभिराज काव्येषु नारी शक्ति विमर्शः इति नवीनं विषयम् आदाय अस्माकं मध्ये अग्रजाः डॉक्टर राजकुमार मिश्र महोदयाः समुपस्थिताः। वयम् अतीव मुदिताः जाताः एतेषां महोदयानां व्याख्यानं श्रुत्वा, यत् अभिराज गुरवः तु आधुनिक कालिदास तुल्याः वर्तन्ते, तेषां काव्य विषये न किमपि वयं वक्तुं समर्थाः। अतीव उत्कृष्टानि काव्यानि महीयांसि काव्यानि तैः रचितानि। तर्हि तेषु काव्येषु नारी शक्ति विषये के विमर्शाः संजाताः तेषां विषये, यतोहि कविः करोति काव्यानि रसं जानन्ति पंडिताः। एते पंडिताः मुख्यवक्तारः ये सन्ति डॉक्टर राजकुमार मिश्र महोदयाः अतीव पंडिताः सन्ति। एतेपि कवयः सन्ति, प्रख्याताः प्रथिताः कवयः सन्ति। तर्हि एकः कवि अपरस्य कवेः का भावना अस्ति काव्येषु स सम्यक् अनुभवितुं शक्नोति। तथापि एते बाल्यकालादेव तेषाम् अतीव प्रीतिभाजाः सन्ति। छात्रजीवनादेव काश्यां यदा सम्पूर्णानन्द संस्कृत विश्वविद्यालये ते गुरवः कुलपतयः आसन्, तदानीमेव विविध कविसम्मेलनेषु तैः सह वयमपि उपस्थिताः। एतेषाम् अग्रजानां तत्र काव्यपाठः अपि जातः। तदानीं काले एव तैः गुरुभिः एते अतीव प्रशंसिताः। एतेषां कृते तेषाम् अतीव आशीर्वचांसि तदानीम् आसन्। इदानीमपि तेषाम् अतीव प्रीतिः एतेषां कृते भवति। एते विद्वांसः निरन्तरं काव्यानि, यथा वयं सद्यः एव वयं दृष्टवन्तः यत् अभिराज का आधुनिक युग जो महोदयैः यद्दर्शितं, तर्हि अभिराज काव्येषु किं किम् अस्ति नारी शक्ति विषये, गज्जलिकासु किं वर्तते, जानकी जीवन काव्ये किं वर्तते, तेषां सम्यक् उपस्थापनं
सरसम उपस्थापनम अतीव सुमनोहरम उपस्थापनम अस्माकं मध्ये एतैः प्रस्तुतम अतीव अस्माकं मनः मोमुद्यते। अहं तु बहु काव्यं गुरुचरणानां न पठितवान्, किन्तु अद्य एतेषां व्याख्यानं श्रुत्वा यत् किमपि तत्त्वरूपेण नारी विषये तेषां काव्येषु आसन् तत्सर्वं एभिः अत्र संक्षेपेण सारगर्भितरूपेण अत्र उपस्थापितम्। एते अतीव प्रणम्याः धन्यवादार्हाः। एतेषां चरणकमलेषु मम सादरं प्रणतिः। तथा च अत्र ये समुपस्थिताः श्रोतृरूपेण महोदया प्रोफेसर मंजुलता शर्मा महोदयाः, एतासामपि महोदयानाम् अतीव हार्दं धन्यवादं विज्ञापयामि। एताः प्रतिदिनं समयेन अत्र उपस्थिता भूत्वा श्रोतृरूपेण वक्तृरूपेण अपि एताः महोदयाः पूर्वम् आसन्नेव। तर्हि प्रतिदिनं अत्र आगच्छन्ति पटले, अस्माकम् उत्साहं वर्धयन्ति। एतेषां हार्दं धन्यवादं विज्ञापयामि। अस्माकम् अग्रजाः युवकवयः अस्माकं प्रेरकाः डॉक्टर अरविंद कुमार तिवारी महोदयाः अपि प्रणम्याः धन्यवादार्हाः। एतेपि अत्र आगत्य अस्माकम् उत्साहं वर्धयन्ति, अस्मान् प्रेरयन्ति किमपि कर्तुं संस्कृताय। एतेषां वारं वारं हार्दं धन्यवादं विज्ञापयामि। अस्माकं मित्राणि डॉक्टर प्रभात कुमार सिंह महोदयाः अत्र दृश्यन्ते। एतेषां महोदयानामपि हार्दं धन्यवादं विज्ञापयामि। निरन्तरम् एते अस्माकं संलग्नाः अस्मासु वर्तन्ते। पुष्पराज शर्मा महोदयाः वर्तन्ते अत्र, एतेषामपि हार्दं धन्यवादं विज्ञापयामि। अत्र संचालकत्वेन समुपस्थिताः अस्माकं मित्राणि अग्रजाः डॉक्टर अविनेन्द्र कुमार पांडेय महोदयाः, तेषामपि हार्दं धन्यवादं विज्ञापयामि। तथा च विश्व संस्कृत कुटुम्बकम् इति फेसबुक पटले ये केपि संलग्नो भूत्वा अस्मान् शृण्वन्ति, भविष्यकाले अपि श्रोष्यन्ति। तथा च यूट्यूब मार्गदर्शन पटले अपि ये केपि श्रोतारः सन्ति तेषां सर्वेषां हार्दं धन्यवादं विज्ञापयामि। तथा च अस्याः महनीय संगोष्ठ्याः ये आयोजकाः सन्ति, एतेषां मनसि नितनवीनाः विचाराः समुद्भवन्ति। तान् विचारान् अत्र अस्माकं मध्ये एते आनयन्ति, अस्मान् अपि योजयन्ति। निरन्तरं नव कार्यक्रमाणाम् आयोजनम् एते कुर्वन्ति। इदानीं संस्कृतजगति एते अत्यन्तं प्रथिताः संस्कृतसेवकरूपेण इदानीं पूज्यन्ते, सम्मान्यन्ते। एतेषामपि हार्दं धन्यवादं विज्ञापयामि। चातुर्वेद संस्कृत प्रचार संस्थानस्य ये राष्ट्रीय अध्यक्षाः अस्माकं गुरुचरणाः प्रोफेसर हरिप्रसाद अधिकारी महोदयाः सन्ति, तान् अपि प्रणमामि। तथा च ये केपि सूक्ष्मरूपेण अथवा भौतिकरूपेण ये केपि अत्र संलग्नाः अस्माकं मध्ये, तान् सर्वान् प्रणमामि, हार्दं धन्यवादं तेभ्यो विज्ञापयामि। तथा च पुनः पुनः अद्यतनीयस्य मुख्य वक्तृमहोदयस्य धन्यवादं विज्ञाय तथा च सर्वान् प्रणम्य विरमामि। सर्वेभ्यो नमो नमः। नमो नमः, धन्यवादः। यथा वैदुष्यपूर्णं व्याख्यानं तथैव वैदुष्यपूर्णं भवदीयम् एतद् आभारज्ञापनम्। एवमेव प्रतिदिनं भवतां सहृदयानां तावत् उपस्थित्या अयं कार्यक्रमः उत्कृष्टताम् एधताम् इति मदीया काचित् प्रार्थना मम अभिलाषो वर्तते। अतः श्वः पुनरपि एकं विशिष्टं तावद् व्याख्यानं वयं श्रोतुम् अत्र उपस्थिताः भवेम इति अद्यैव निमन्त्रणं भवन्तः अङ्गीकरिष्यन्ति।
श्वः अस्माकम् अद्यतनस्य कार्यक्रमस्य ये खलु सञ्चालकाः भवन्ति श्रीमन्तः डॉक्टर अवनीन्द्र कुमार पाण्डेवर्याः, एतेषां वयं एकं विशिष्टं तावत् व्याख्यानं श्रोष्यामः इति सूचनां प्रदाय इदानीं शान्तिमन्त्रेण समापनं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिर्भवतु। अमर वाणी विजयताम्, अमर वाणी विजयताम्। जय माता दी, नमो नमः। पुनर्मिलामः। अभी इसे YouTube